मिथिला मङ्गलस्तोत्रम् सुधातुल्यजलैर्युक्ता यत्र सरः सरिद्वराः तस्यै सरः सरिद्वैत्यै मिथिलायै सुमङ्गलम्। यत्रोद्यानानि शोभन्ते वृक्षैः सफलपुष्पकैः तस्यै चोद्यानयुक्तायै मिथिलायै सुमङ्गलम्। यत्र दार्शनिका जाता श्रीमध्वोदायनादयः तस्यै विद्वद्विशिष्टायै मिथिलायै सुमङ्गलम्। यस्यां पुर्या मुदूडा च रामेण जनकात्मजा तस्यै महोत्सवाद्यायै मिथिलायै सुमङ्गलम्। सीतारामपदस्पर्शात् पुण्यशीला च यच्चितिः तस्यै च पापपहारिण्यै मिथिलायै सुमङ्गलम्। जानकी जन्म भूमिर्या भक्तिदा मुक्तिदा तथा तस्यै महाप्रभावायै मिथिलायै सुमङ्गलम्।